ॐ अथ श्रीगणेशपञ्चरत्नस्तोत्रम् मुदाकरातमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितभ्यदैत्यकं न नमामितं न विनायकम् न तेतरातिभीकरं न वोदितार्कभास्वरं न मत्सुरारिनिर्जरं न तादिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदत्तकुञ्जरं दरेतरोदरं वरं वरे कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजन्मचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं ऋदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि महागणेश महागणेशपञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातकेरिधिस्मरन् गणेश्वरम् अरोगतां दोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति शोचिरात् समाहितायुरष्टभूतिमभ्युपैति शोचिरात् समाहितायुरष्टभूतिमभ्युपैति शोचिरा